नमस्काराः श्रोतृवृन्देभ्यः। अस्मिन् बहुप्रतीक्षिते कार्यक्रमे भवतां समेषां हार्दं स्वागतमस्ति। श्रोतारः, सुभाषितानुभागात् भावपूर्णम् एक भारतं श्रेष्ठ भारतं यावत् 8 वर्गेषु विभाजिते एतस्मिन् कार्यक्रमे भवन्तः सर्वे श्रोष्यन्ति रोमाञ्चकारिणम् एनं साप्ताहिकी कार्यक्रमम् स्वीयया उद्घोषिकया निधि तिवारी इत्यनया साकम्। तावत् सज्जाः भवन्तु सर्वे आनन्दार्थं मनोरञ्जनाय च। श्रोतारः, कार्यक्रमस्य शुभारम्भं सुभाषितेन समं कुर्मः वयम्। ततः प्रभागोऽयं प्रस्तूयते पुनीतत्रिपाठिना। न धर्मशास्त्रं पठतीति कारणम् न चापि वेदाध्ययनं दुरात्मनः स्वभाव एवात्र तथातिरिच्यते यथा प्रकृत्या मधुरं गवां पयः। प्रियमित्राणि, अस्य कार्यक्रमस्य अन्तर्गतं सम्प्रति प्रसङ्गानुभागः गीयते नरेन्द्रदत्तसेमवालेन। मिलित्वा आयान्तु, शृणुमः वयम्। विश्वं दर्पणदृश्यमाननगरी तुल्यं निजान्तर्गतम् पश्यन्नात्मनि मायया बहिर्बोधभूतं यथा निद्रया। श्रोतारः, त्वरितगत्या देशविदेशयोः समसामयिकवार्ताः प्रस्तौति सम्प्रति अस्माकं सहयोगिनी सुषमा कुमारी। भवन्तः शृण्वन्तु कृपया। प्रधानमन्त्रिणा नरेन्द्रमोदिना रूसदेशे कजान क्षेत्रे ब्रिक्स राष्ट्राणां सम्मेलने चीनदेशीय राष्ट्रपतिना शी जिनपिंग वर्येण साकं द्विपाक्षिकवार्ता विहिता। भारत-पाकिस्तानोभौ देशौ श्रीकरतारपुर साहिब वीथ्यां सम्प्रवर्तमान सन्धेः अवधिः 5 वर्षाणि यावत् विवर्धन निर्णये सहमतौ जातौ। 55तमीये अन्ताराष्ट्रिय चलच्चित्र महोत्सवाय प्रतिनिधिः पञ्जीकरणं प्रारब्धम्। प्राशासनिक स्वामित्वयुतेन BSNL इति समवायेन ग्राहकान् आकृष्टुं 7 नूतन ग्राहक केन्द्रित सेवाः आरब्धाः। अन्ताराष्ट्रिय मुद्राकोषेण प्रतिपादितं यत् प्रवर्तमान वित्तवर्षाय भारतदेशस्य सकल गृहीयोत्पाद वृद्धिदरस्य अनुमानं 7% यावत् सन्धारयिष्यति। ACC इति पुरुष 20-20 इमर्जिंग दलम् एशिया चषके अल अमीरात देशे भारत A दलेन समं स्पर्धितम्। प्रिय बान्धवाः, अद्य अस्माकं मध्ये एकस्य विशिष्ट उपस्थितिः अस्मत्कृते सौभाग्यस्य सम्मानस्य च विषयो वर्तते। बहुविधसम्मानेन अहं ज्ञानविज्ञान विभागस्य अन्तर्गतं संवादाय आह्वयामि श्री लालबहादुर शास्त्री राष्ट्रिय संस्कृत विश्वविद्यालयस्य पौरोहित्य विभागस्य प्रोफेसर रामराज उपाध्याय महाभागम्। एतेन विदुषा सह संवादं साधयति अस्माकं सहयोगी सुरेश चन्द्र शर्मा। येनाक्षर समाम्नाय मधिगम्य महेश्वरात् कृष्णं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। प्रियाः सुरभारती समुपासकाः श्रोतृवर्याः, अतीव हर्षस्य विषयः यत् आकाशवाण्यां संवादाय अद्य अस्माभिः सह विराजन्ते नवदेहलीस्थे श्री लाल बहादुर शास्त्री राष्ट्रिय संस्कृत विश्वविद्यालये पौरोहित्य विभागे आचार्याः श्रीमन्तः प्रोफेसर रामराज उपाध्याय महाभागाः। श्रीमताम् उपाध्याय महोदयानां हर्षातिरेकाभिनन्दन वचोभिः आकाशवाणी पक्षतः अहं सुरेश चन्द्र शर्मा हार्दिकम् अभिनन्दनं स्वागतं च व्याहरामि। अहमपि अनुगृहीतोऽस्मि। मान्यवर्याः, संवाद प्रभागस्य एतस्य प्रथमे अंशे प्रश्नः यत् अस्माकं संस्कृति निधाने संस्काराणाम् अतीव महत्वम्। अद्य श्रोतारः ज्ञातुमिच्छन्ति यत् संस्काराः कति भवन्ति, तेषां समेषां संस्काराणाम्
अस्माकं जीवने किं महत्त्वं कृपया ज्ञापयन्तु। अतीव सम्यक् महोदयाः। संस्काराणां विषये भारतीय संस्कृतौ सर्वाधिकं ज्ञानं विदितम् अस्ति। एतं निश्चितम् अस्ति यत् संस्काराणां संख्या कति वर्तते। तस्मिन् विषये विविधाम् आचार्याणां मते विविधां संख्याम् इति प्राप्यते। यथा आश्वलायनस्य मते 11 संस्काराः सन्ति, पारस्करस्य मते 13 संस्काराः सन्ति। अनेन प्रकारेण 16 संस्काराः विदिताः सन्ति व्यासस्य मते। गौतमस्य मते 48 संस्काराः सन्ति। आङ्गिरस स्मृतौ 25 संस्काराः सन्ति। अनेन प्रकारेण संस्काराणां संख्या विषये आचार्येषु विविधं मतं शास्त्रेषु दृश्यते। परञ्च सामान्य रूपेण 16 संस्काराणां नामानि सर्वे जानन्ति वदन्ति। गर्भाधान मतश्च पुंसवनकं सीमन्तजाताविधं नामाख्यं सह निष्क्रमेण च तथा अन्नप्राशनं कर्म च चूडाख्यो व्यतबृन्धकोऽप्यथ चतुर्वेदव्रतानां पुनः कीशान्तः सविसर्गकः परिणयः स्यात् षोडशी कर्मणाम्। प्रायः अस्माकम् आम् महोदयः सम्यक् वदितवान्। अस्माकं भारतीय संस्कृतौ 16 संस्काराणां विशिष्टं महत्त्वम् अस्ति। सर्वत्र प्रायः ये हिन्दू जनाः सन्ति, सनातन जनाः सन्ति, ते संस्काराणां सम्पादनं यथा रीत्या कुर्वन्ति। यतोहि नामकरण संस्कारः यथा रीत्या यथा परम्परया वा। हाम्, यथा परम्परा, सर्वेषां परम्परा अपि अस्ति, सत्यं। तर्हि ये परम्परानुसारेण नामकरण संस्कारः, जातकर्म संस्कारः, अनेन प्रकारेण अक्षरारम्भ संस्कारः, अन्नप्राशन संस्कारः सामान्य रूपेण सर्वे जनाः कुर्वन्ति। यतोहि जातकस्य प्रथम प्रकरणं प्रारम्भः भवति अनेन संस्कारेण। यथा अक्षरारम्भ संस्कारः अस्ति तर्हि अत्र किं भवति, अक्षरस्य आरम्भः भवति, अक्षरस्य आरम्भः। अनेन विधिना सर्वत्र एवं दृश्यते कि यत् किमपि प्रारम्भः क्रियते तस्य प्रारम्भः संस्कारेण भवेत्, अस्माकं इष्ट देवतानां पूजन पूर्वकं भवेत् इति भारतीय संस्कृति अस्ति। इष्ट पूजनम् अस्माकं संस्कृतौ महत्वपूर्णं। सम्यक् सम्यक्, इष्ट पूजनं तु भवति एव। यतोहि आशीर्वादेन विना किमपि नास्ति। आशीर्वाद ग्रहणं कृत्वा सर्वं क्रियते। यतोहि संस्कारो हि गुणान्तराधानम् उच्यते। संस्कारं नाम किमस्ति, गुणानाम् अन्तराधानम्। अर्थात् अस्माकं ये शिशवः सन्ति तेषु कथं गुणानाम् आधानं भवेत्, गुणाधिक्यं कथं भवेत्। अतः संस्काराणाम् आधानार्थं, गुणानाम् आधारार्थं संस्काराणाम् आवश्यकता अस्ति, संस्काराणां महत्त्वं विद्यते। बहु सम्यक्तया प्रतिपादितं महोदयाः। भवद्भिः सम्प्रति प्रश्नः पुंसवन संस्कारस्य मुहूर्त विषये धर्मशास्त्रेषु किम् उपदिष्टं वर्तते, एतद्विषये अस्माकं श्रोतारः ज्ञातुमिच्छन्ति। अति रोचते यत् किमपि भवन्तः पृच्छन्ति। यतोहि पुंसवन संस्कारस्य विषये तत्र पुंसा नक्षत्रेण इति निर्देशः अस्ति। अर्थात् पुरुष नक्षत्रेषु मृगशिरा, पुष्य, मूल, श्रवण, पुनर्वसु, हस्त इत्यादिषु नक्षत्रेषु तत्र स्वीकृतिः अस्ति। एतेषु एव नक्षत्रेषु आम्, तो एतेषु नक्षत्रेषु तत्र पुंसवन संस्कारस्य विधानं क्रियते। तत् किं क्रियते, तत् न्यग्रोध मूलस्य, न्यग्रोधावरोह मूलस्य शङ्कून् कुशकण्टकान् सोमलतायाः पेषणं कृत्वा, उदपेषणं जलेन सह पेषणं कृत्वा नार्याः दक्षिणनासिकायाम् आसिञ्चनं करोति भर्ता इति विधानम् अस्ति। सामान्य रूपेण एतद् विधानम् अस्ति। यथा भवन्तः उक्तवन्तः आसन् यत् इष्टपूजनं, तत्पूर्वम् इष्टपूजनम् अपि क्रियते। यतोहि गणेशाम्बिका पूजनं, षोडश मातृका, सप्तघृत मातृका, नवग्रह पूजनं, एतत् सर्वं पूर्वं भवति। यतोहि आशीर्वादात्मिका अस्ति अस्माकं
अस्माकं संस्कृतिः। अतः सर्वेषु कार्येषु आरम्भे आशीर्वादस्य प्राप्तिर्भवेत्, तदनन्तरं कार्यं क्रियते। तर्हि तत्र तिथिविचारः अपि कर्तव्यः अस्ति। कासु तिथिषु पुंसवन संस्कारः क्रियते, वारविचारः अपि अस्ति। यथा गुरुवासरे, रविवासरे, सोमवासरे श्रेष्ठम् अस्ति मुहूर्तम्। तिथि विषय ज्ञापयन्तु। अमावास्या, द्वादशी, षष्ठी, अष्टमी है न, एतासु तिथिषु प्रायः पुंसवन संस्कारः श्रेष्ठं भवति। अस्मिन् पक्षे विविधां मताम् अपि दृश्यते। यतोहि द्वितीये तृतीये मासे न भवति चेत् अग्रेपि भवितुं शक्यते, परञ्च विदुषां मतम् अस्ति यत् द्वितीये तृतीये मासे यदि पुंसवन संस्कारः भविष्यति चेत् तस्य फलं सम्यक्तया द्रष्टुं शक्यते। अतः पुंसवन संस्कारस्य विशिष्टं महत्त्वम् अस्ति। सर्वेषां कृते अयं संस्कारः आचरणीयो विद्यते। अस्मिन् संस्कारे किञ्चित् विशिष्टं नास्ति, केवलं साधारण पूजनं, तदनन्तरम् औषधिपूर्वकं यथा मया पूर्वम् उक्तं तस्य स्वीकरणम् अस्ति, तस्य दक्षनासिकायां ग्रहणम् अस्ति, दक्षनासिकायाम् आसिञ्चनम् अस्ति। दक्षनासिकायां। महोदयाः, भवद्भिः एतद्विषये सम्यक्तया मतं प्रतिपादितं। सम्प्रति संस्कारादितरः एकः प्रश्नः, यत् अस्माकं सनातनधर्मिणां महत्वपूर्ण पर्वणि दीपावल्यां वर्तमान पूजन विषये नैके मताः समुपस्थिताः सन्ति, यत् मासस्यास्य 31 दिनाङ्के अथवा नवम्बर मासस्य प्रथमे दिनाङ्के वा लक्ष्मी पूजनं, दीपावली पूजनं वा करणीयम्। एतद्विषये अस्माकं श्रोतारः ज्ञातुमिच्छन्ति कदा अस्माभिः लक्ष्मी पूजनं, दीपावली पूजनं वा करणीयं, तत्श्रेष्ठं भविष्यति इति विषये कृपया ज्ञापयन्तु। अतीव शोभनम्। दीपावली विषये यद् भवता पृष्टम् तस्मिन् विषये विदुषां मते मतद्वयं प्राप्यते। 31 दिनाङ्के करणीयः, 1 नवम्बर दिनाङ्के करणीयः इति उभयोः दिवसयोर्मध्ये। परञ्च अधिकाधिक विदुषां निर्णयः यत् प्राप्यते तत् 31 दिनाङ्के करणीयः इति स्पष्टम् अस्ति। यतोहि प्रदोषकाले 31 दिनाङ्के अमावास्या प्राप्यते, रात्रिपर्यन्तम् अमावास्या अस्ति। 31 दिनाङ्के 31 दिनाङ्क, अतः 31 दिनाङ्के श्रेष्ठम् अस्ति। पुनः 1 नवम्बर दिनाङ्के यद् अस्ति तत् सायङ्काले किञ्चित् कालपर्यन्तम् एव अमावास्या प्राप्यते। तत्र विदुषां मते रजनी इति शब्दस्य प्रयोगः क्रियते, परन्तु रजनी रात्रियुक्ताः शब्द स्पष्टं करोति कि रात्रि अस्ति। रात्रि मध्ये अमावास्या न गच्छति 1 दिनाङ्के। अतः 31 दिनाङ्के प्रायशः जनाः लक्ष्मी पूजनं करिष्यन्ति, यतोहि कर्म कालं तत्रैव अस्ति। दरिद्र निस्सारणं, लक्ष्मी पूजनम्, उल्कामुख प्रदर्शनम्, एतेषां कार्याणां तत्र वैशिष्ट्यम् अस्ति। तर्हि लक्ष्मी पूजने, दीपावली पूजनम् एतेषां वैशिष्ट्यं वर्तते। एतेषां कार्याणां वैशिष्ट्यम् अस्ति। इमानि सर्वाणि कार्याणि भवन्ति च अपि अस्माकं सर्वेषां गृहे। तर्हि 1 नवम्बर दिनाङ्के यदि क्रियते चेत् तत्तु अमावास्या न प्राप्यते चेत् कथं भविष्यति। अतः 31 वरम् अस्ति। अस्मिन् बहु शास्त्रार्थम् अस्ति, परञ्च सर्वेषां कृते समयः अपेक्षते। बहु धन्यवादाः। मान्यवर्याः, अद्य भवद्भिः संस्काराणां विषये, दीपावली पूजन विषये, लक्ष्मी पूजन विषये वा यत् प्रतिपादितं तैः वचोभिः वयम् अस्माकं श्रोतारः अनुगृहीताः। पौनः पुण्येन आकाशवाणी पक्षतः हार्दाः धन्यवादाः, सादरं प्रणामाः, नमो नमः। अहमपि भवतां यत् सञ्चालनम् अभवत् तस्य कृते धन्यवादान् वितनोमि। तथा च अस्मिन् पुण्यकार्ये ये जनाः, ये कर्मचारिणः सन्ति, ये अधिकारिणः सन्ति, ये अत्र सम्मिलिताः सन्ति, तेभ्यः सर्वेभ्यः भूरि भूरि धन्यवादान् वितनोमि, अभिनन्दनम् अपि करोमि। यतोहि एतत् प्रकारकं कार्यं समाजस्य उपकाराय आवश्यकम् अस्ति। अस्माकं भारतीय संस्कृतौ रक्षणाय
एतद् अतीव उपयुक्तं कार्यक्रमः अस्ति। धन्यवादार्हाः भवन्तः सन्ति। ओम नमो नमः। प्रणामाः। जयतु संस्कृतं, जयतु भारत। धन्यवादाः महोदयाय। श्रोतारः, संस्कृत दिग्दर्शन प्रभागे अधुना पुरुषोत्तम शर्मणा निगद्यते संस्कृत जगति क्रियमाणाः विभिन्नाः कार्यक्रमाः संगोष्ठ्यश्च। ततस्तावत् रुच्यनुसारं कार्यक्रमान् अवधानेन शृण्वन्तु सर्वे। गुरुवासरे अक्टोबर् 24 उडुपीनगरे 51तमम् अखिलभारतीयप्राच्यविद्यासम्मेलनम् आयोजितम्। अस्मिन् सम्मेलने केन्द्रीयसंस्कृतविश्वविद्यालयस्य प्रकाशनानुभागपक्षतः सरलसंस्कृतेन विरचितानां सप्तानां संक्षेपग्रन्थानां लोकार्पणम् अभवत्। विगते सप्ताहे कामेश्वरसिंहदरभङ्गा संस्कृतविश्वविद्यालये चन्द्रगुप्तसाहित्यमहोत्सवः समायोजितः। महोत्सवेऽस्मिन् साहित्यिकगतिविधयः महतोल्लासेन परिपालिताः। संस्कृतभाषायाः वैदिकवाङ्मयस्य च विद्वान् प्रोफेसर् दयानन्द भार्गवः पञ्चत्वे निलीनः। राष्ट्रपतिसम्मानिताय प्रोफेसर् दयानन्द भार्गवाय संस्कृतजगतः श्रद्धाञ्जलयः। प्रियाः बालाः, भवद्भ्यः सर्वेभ्यः अस्माकं सहयोगिनी साधना शर्मा श्रावयति आनन्दकरं किमपि शीर्षकयुतं विषयम्। बालाः, तावत् एनं मोदकरं प्रभागं मिलित्वा शृण्वन्तु। बालाः, दीपावलीपर्व समीपे एव, तस्यैव उत्साहः खलु? अद्य अहम् अस्य एव कथां श्रावयामि। प्राचीनकाले अयोध्यानगरे राजा दशरथः निवसति स्म। तस्य 4 पुत्राः आसन्। रामः, भरतः, लक्ष्मणः, शत्रुघ्नश्च। अत्र श्रीरामः सुशीलः, शक्तिशाली च आसीत्। एकदा राजा दशरथः रामं वनं गन्तुम् आज्ञां दत्तवान्। तदा रामः सीतया लक्ष्मणेन च सह वनं गतवान्। वनवासे ते बहूनि दुःखानि अनुभूतवन्तः। रावणेन सीता अपहृता। रावणः एकः राक्षसः आसीत्। तदा रामः हनुमतः सुग्रीवस्य च सहायतया रावणं युद्धे पराजितवान्। सीतां च पुनः स्वगृहम् आनयत्। अस्मिन् एव दिवसे रामः सीतया लक्ष्मणेन च सह अयोध्यानगरं प्रत्यागच्छत्। अयोध्यावासिनः दीपैः स्वागतं कृतवन्तः। अतः पर्वणः नाम दीपावली अभवत्। बालाः, वस्तुतः श्रीरामः मर्यादापुरुषोत्तमः पितुः आज्ञायाः पालनं कृतवान्। अतः सर्वत्र विजयी अपि अभवत्। तर्हि बालाः, कथायाः शिक्षा अस्ति यत् अस्माभिः सदैव मातुः पितुः आज्ञायाः पालनं करणीयम्। अस्तु बालाः, दीपावलीपर्वणः शुभकामनाः। मे प्रियाः श्रोतारः, अस्माकं देशस्य समृद्धन्यासस्य विविधतायाः च रक्षणार्थं भाषा एकेन सूत्रान्वितकार्यरूपेण कार्यं करोति। मुदितावेतालः अनेकासु भाषासु कानिचन वाक्यानि सुष्ठुतया कथयति अस्मिन् प्रभागे। प्रथमं वाक्यमस्ति, ऋग्वेदः जगतः प्राचीनतमः ग्रंथः विद्यते। पहला वाक्य है, ऋग्वेद विश्व का सबसे प्राचीनतम ग्रंथ है। बंगाली में ऋग्वेद विश्वेर प्राचीनतम ग्रंथो। द्वितीयं वाक्यमस्ति, ऋग्वेदस्य विभाजनं द्विधा प्राप्यते। दूसरा वाक्य है, ऋग्वेद का विभाजन 2 रूपों में प्राप्त होता है। बंगाली में ऋग्वेद 2 रूपे विभक्तो। तृतीयं वाक्यमस्ति, मंडलक्रमे अथ च अष्टकक्रमे ऋग्वेदः प्राप्यते। तीसरा वाक्य है, मंडल क्रम में और अष्टक क्रम में ऋग्वेद प्राप्त होता है। बंगाली में मोण्डोलक्रमे और अष्टोकक्रमे ऋग्वेद प्राप्तो। धन्यवादाः। प्रियमित्राणि, कार्यक्रमस्य अयं अङ्कः अधुना अवसीयते। अयं कार्यक्रमः कथमस्ति तथा च कार्यक्रमाय स्वीय प्रतिक्रियाः, प्रेरणावचांसि च अवश्यमेव भवन्तः
nsdsanskrit@gmail.com इत्यत्र सम्प्रेष्य माम् अनुज्ञापयन्तु। नमो नमः। जयतु संस्कृतं, जयतु भारतम्।